द्वादश स्कन्धः अथ पंचमोऽध्यायः 5th chapter from श्लोका 1. श्रीशुक उवाच अत्रानुवर्ण्यते भीक्ष्णं विश्वात्मा भगवान् हरिः। यस्य प्रसादजो ब्रह्मा रुद्रक्रोध समुद्भवः। त्वं तु राजन् करिष्येति पशुबुद्धिमिमां जहि। न जातः प्रागभूतोऽद्य देहवत्त्वं न नङ्क्ष्यसि। न भविष्यसि भूत्वा त्वं पुत्रपौत्रादिरूपवान्। बीजाङ्कुरवद्देहे व्यतिरिक्तो यथा नलः। बीजाङ्कुरवद्देहे व्यतिरिक्तो यथा नलः। स्वप्ने यथा शिरश्छेदम् पञ्चत्वाध्यात्मनः स्वयम्। यस्मात् पश्यति देहस्य तत आत्मा ह्यजोमरः। घटे भिन्ने यथाकाश आकाशस्याद्यथा पुरा। एवं देहे मृते जीवः ब्रह्म सम्पद्यते पुनः।
सृजति वै देहान् गुणान् कर्माणि च आत्मनः तन्मनः सृजते माया ततो जीवस्य संस्कृतिः देहादिष्टानवर्त्यग्नि संयोगो यावदीयते ततो दीपस्य दीपत्वम् एवं देहकृतो भवः रजः सत्त्वतमो वृत्त्या जायते त विनश्यति तत्रात्मा स्वयं ज्योतिः यो व्यक्ताव्यक्तयोः परः आकाश इव च आधारः ध्रुवोऽनन्तोपमस्ततः एवमात्मानमात्मस्थम् आत्मनैवामृषः प्रभो बुद्ध्यानुमानगर्भिण्या वासुदेवानुचिन्तया चोदितो विप्रवाक्येन नत्वां धक्ष्यति तक्षकः मृत्यवो न उपदक्ष्यन्ति मृत्युना मृत्युमीश्वरम् मृत्युमीश्वरम्
परं धाम ब्रह्माहं परमं पदम् एवं समीक्षन्न आत्मानम् आत्मन्याधाय निष्कले दशन्तं तक्षकं पादे लेलिदानं विशाननैः न द्रक्ष्यसि शरीरं च विश्वं च पृथगात्मनः एतत्ते कथितं तात यथात्मा पृष्टवान् नृप हरेर्विश्वात्मनश्चेष्टां किं भूयः श्रोतुमिच्छसि इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे ब्रह्मोपदेशो नाम पंचमोऽध्यायः।